ॐ सरस्वत्यै नमः ॐ महाभद्राय नमः ॐ महामायायै नमः ॐ वरप्रदायै नमः ॐ श्रीप्रदायै नमः ॐ पद्मनिलयायै नमः ॐ बत्माक्षयै नमः ॐ पद्मभक्त्राय नमः ॐ शिवानुजायै नमः ॐ पुस्तकप्रदे नमः ॐ ज्ञानमुत्राय नमः ॐ रमाय नमः ॐ परायै नमः ॐ कामरूपाय नमः ॐ महाविद्यायै नमः ॐ महापादकनाशिन्यै नमः ॐ महाश्रयायै नमः ॐ मालिन्यै नमः ॐ महाबोहायै नमः ॐ महाभुजायै नमः ॐ महाबाहायै नमः ॐ महाशायै नमः ॐ दिव्याङ्गायै नमः ॐ सुरवन्दिरायै नमः ॐ महाकायै नमः ॐ महापासायै नमः ॐ महाकारायै नमः ॐ महायै नमः ॐ बीदाय नमः ॐ विमलाय नमः ॐ विश्वाय नमः ॐ विद्युन्मालायै नमः ॐ वैष्णव्यै नमः ॐ चन्द्रिकाय नमः ॐ चन्द्रवदनायै नमः ॐ चन्द्रलेखाविभूषिदायै नमः ॐ सावित्र्यै नमः ॐ सुरसायै नमः ॐ देवै नमः लङ्कारपूषिदायै नमः ॐ वाग्देवे नमः ॐ वसुधायै नमः ॐ तीव्रायै नमः ॐ महाभत्रायै नमः ॐ महापलायै नमः ॐ बोकतायै नमः ॐ भारत्यै नमः ॐ बमायै नमः ॐ गोविन्दायै नमः ॐ कोमत्यै नमः शिवायै नमः ॐ जडिलायै नमः ॐ विद्यावावासाय नमः ॐ विन्द्याचलविराजिदायै नमः ॐ चंडिकायै नमः ॐ वैष्णव्यै नमः ॐ ब्राह्मै नमः ॐ ब्रह्मज्ञानैकसादानाय नमः ॐ सौदामन्यै नमः ॐ सुधामूर्त्यै नमः ॐ सुभद्राय नमः ॐ सुरभोदिदाय नमः ॐ वासिन्यै नमः ॐ सुनासायै नमः ॐ विनित्राय नमः ॐ पद्मलोचनायै नमः ॐ विद्यारूय नमः ॐ विशालाक्षयै नमः ॐ ्रह्मजायाय नमः ॐ महापलाय नमः ॐ त्रयी मूर्तये नमः ॐ त्रिकालज्ञाय नमः ॐ त्रिगुणायै नमः ॐ शास्त्ररूपिण्यै नमः ॐ सुरप्रमदिन्यै नमः ॐ सुभदायै नमः ॐ स्वारत्निकाय नमः ॐ रक्तबीजनिकन्दर्यै नमः ॐ सामुण्डायै नमः ॐ अम्बिकायै नमः प्रसरणायै नमः ॐ तूम्रलोचनमत्तनाय नमः ॐ सर्वदेवस्तुदायै नमः ॐ सौम्यायै नमः ॐ सुरासुरनमस्कृतायै नमः ॐ कालरात्र्यै नमः ஓம் கலாதராயை நமக ஓம் ரூப சௌபாகதாயின் நமக ஓம் வாகேவை நமக்க ஓம் வராரோகாயை நமக்க ஓம் வாராகியை நமக ஓம் வாரிதாசனாயை நமக்க ॐ चित्राम्बराय नमः ॐ चित्रकन्दायै नमः ॐ चित्रमाल्यविभूषिदायै नमः ॐ कान्ताय नमः ॐ कामप्रदायै नमः ॐ मन्त्यायै नमः ॐ विद्याधर नमः ॐ श्वेदाननायै नमः ॐ नीलपुजायै नमः ॐ चतुर्वर्त नमः ॐ चतुराननसाम्राज्यायै नमः ॐ रक्तमत्यायै नमः ॐ निरञ्जनायै नमः ॐ हंसासनायै नमः ॐ नीलजङ्कायै नमः ॐ ब्रह्मविष्णुशिवात्मिकायै नमः ॐ समस्त नानाविधमन्त्रपरिमलभद्रपुष्पाणि Samad